पंचतंत्रम् अस्ति दाक्षिणात्ये जनपदे महिलारोप्यं नाम नगरम्। तत्र अमरशक्तिः नाम राजा राज्यं करोति स्म। सः राजा सकलकलासु पारङ्गतः, सर्वनृपैः वन्दितः च। तस्य 3 पुत्राः आसन्, वसुशक्तिः, उग्रशक्तिः, अनेकशक्तिः च इति। किन्तु ते सर्वे मूढाः, विवेकहीनाः च, न तेषां पठने रुचिः। अतः ते किमपि शास्त्रं न अधीतवन्तः। तान् शास्त्रविमुखान् स्वपुत्रान् दृष्ट्वा सः राजा अतीव चिन्ताकुलः। एकदा सः स्वस्य सचिवान् आहूय अवदत्, भोः, यूयं जानीथ एव यत् एते मम 3 अपि पुत्राः शास्त्रविमुखाः, विवेकरहिताः च। अतः यद्यपि मम राज्यं महत् अस्ति, तथापि सौख्यं न आवहति। कथम् एतेषां बुद्धिप्रबोधनं भवति? कथं वा एते शास्त्राणि पठन्ति? किं करणीयम्? यूयम् एव कमपि उपायं सूचयत इति। तदा सुमतिः नाम एकः सचिवः उदकरत्, महाराज, उक्तं च, अनन्तपारं किल शब्दशास्त्रं, स्वल्पं तथायुर्बहवश्च विघ्नाः, सारं ततो ग्राह्यम् अपास्य फल्गु, हंसैर्यथा क्षीरमिवाम्बुमध्यात्। अतः एव एतेषां प्रबोधनार्थं संक्षेपमात्रं शास्त्रं चिन्तनीयम्। विष्णुशर्मा नाम एकः ब्राह्मणः अस्ति। सः सर्वशास्त्रकुशलः, छात्रेषु अपि प्रियः। तस्मै समर्पयतु एतान्, नूनं सः अचिरेण प्रबुद्धान् करिष्यति। तदाकर्ण्य सः राजा विष्णुशर्माणम् आहूय अवदत्, भो भगवन्, मम एतान् पुत्रान् अर्थशास्त्रकुशलान् कुरु, तदा अहं त्वां शासनशतेन योजयिष्यामि। विष्णुशर्मा अवदत्, हे राजन्, न अहं शासनशतेन अपि विद्याविक्रयं करोमि, किन्तु एतान् तव पुत्रान् मासषट्केन यदि नीतिशास्त्रज्ञान् न करोमि, तर्हि स्वनामत्यागं करोमि। अतः तस्य प्रतिज्ञया प्रमुदितः सः राजा सादरं स्वकुमारान् तस्मै समर्पितवान्। तान् पाठयितुं विष्णुशर्मा अपि पञ्चतन्त्राणि रचितवान्। मित्रभेदः, मित्रसम्प्राप्तिः, काकोलुकीयं, लब्धप्रणाशः, अपरीक्षितकारकम्। एतानि पञ्चतन्त्राणि पठित्वा ते राजपुत्राः अपि मासषट्केन नीतिनिपुणाः अभवन्। ततः प्रभृति एतत् पञ्चतन्त्रं नाम नीतिशास्त्रं बालानाम् अवबोधनार्थं भूतले प्रवृत्तम्। उक्तं च, अधीतेय इदं नित्यं नीतिशास्त्रं शृणोति च, न पराभवमवाप्नोति शक्रादपि कदाचन।